व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः प्रचलति। अद्य येषां सूत्राणां व्याख्यानं जायमानं वर्तते तानि सूत्राणि सन्ति समः समिः न हि वृत्ति वृषि व्यधि रुचि सहि तनिषु कौ विश्वग्देवयोश्चटेरद्यञ्चतौ वप्रत्यये सहस्य सद्भिः ध्येयन्तरूपसर्गेभ्योपईत उदनोर्देशे अषष्ठ्य तृतीयास्थस्यान्यस्य दुगाशीराशास्थास्थितोत्सुकोतिकारक रागच्छेषु कोह कत्तत्पुरुषेचि प्रशोदरादीनि यथोपदिष्टम्। एतानि सूत्राणि सन्ति। यतो हि एतेषु सूत्रेषु भाष्यव्याख्यानम् अतीव अल्पं वर्तते, अतएव एतादृशी व्याख्येसूत्राणां संख्या वर्तते। अन्यथा कदाचित् एकस्यैव सूत्रस्य दिनद्वयं दिनत्रयं व्याख्यानं प्रचलति। येषु सूत्रेषु अधिकः भाष्यग्रन्थः भवति। अस्तु तावत् समासमिः इत्यत् समः समी इत्यत् प्रथमं सूत्रम् अद्यतनं व्याख्येयं वर्तते। तद्विषये पूर्वं काशिका दृष्ट्या विचार्यते। सम इत्येतस्य सम इति अयम् आदेशः भवति अञ्चतौ व प्रत्यये उत्तरपदे। वप्रत्ययान्ते उत्तरपदे इत्युक्तमस्ति। अतएव अत्र ध्येयं वर्तते। यतो हि क्युप प्रत्यये क्विन् प्रत्यये विच प्रत्यये ण्वी प्रत्यये एतेषु चतुर्षु प्रत्ययेषु अवशिष्टः केवलं वकारः भवति। अनन्तरं तस्य वेरप्रयुक्तस्य इति सूत्रेण लोपः भवति। किन्तु निबन्धत्वेन वकारस्य गणना नास्ति। अनुबन्धत्वेन तत्र ण्वी इत्यत्र नकारस्य इकारस्य, विच् इत्यत्र इकारस्य चकारस्य, क्युन् इत्यत्र ककारस्य इकारस्य नकारस्य, क्युप् इत्यत्र ककारस्य इकारस्य पकारस्य एतेषां गणना वर्तते। अतएव वप्रत्ययान्ते उत्तरपदे इत्युक्तं वर्तते। तेन सम्यक् समञ्चतीति सम्यक् इति विग्रहः भवति। अत्र समञ्चतीति विग्रहे अत्र क्युप् प्रत्ययः अत्र क्युप् प्रत्यय क्षम्यतां तत्र अत्र क्युन् प्रत्ययः भवति। अत्र क्युन् प्रत्यय विधायकं यत् सूत्रं वर्तते येन अत्र क्युन् प्रत्ययः भवति तत् सूत्रमस्ति। तावत् कथयामि।
ऋत्विक ददृक् स्रग दिगुंचि दिगुष्णिक अंचु युज क्रुंचांग च अत्र अंचु इति पदम आगतम वर्तते अनेन सूत्रेण अत्र क्युन प्रत्ययः भवति अतः क्युन प्रत्ययान्तः अत्र अंच शब्दः वर्तते अतएव वह प्रत्ययेन तस्य ग्रहण प्रत्ययान्तत्वेन तस्य ग्रहणं भवति तस्मिन् परे अत्र सम इति उपसर्गस्य स्थाने सम इति आदेशः अनेन सूत्रेण क्रियते तेन सम्यक् सम्यञ्च सम्यञ्च एवं भूतः प्रयोगः एतस्य सिद्ध्यति अत्रैव यस्य सूत्रस्य समः सम इति सूत्रेण सहैव व्याख्यानं वर्तते भाष्यग्रन्थे तत्सूत्रमस्ति न हि वृत्ति वृषि व्यधि रुचि सहि तानिषु को अर्थात नह धातु वृतु धातु वृष धातु व्यध धातु रुच धातु सह धातु तन धातु इत्येतेषु क्युन प्रत्ययान्तेषु उत्तरपदेषु सत्सु किं भवति पूर्वपदस्य दीर्घः भवति कुत्र संहितायां विषये न इत्यस्य उदाहरणं भवति उपानत् परिणत वृतु धातु यत्र निवृत उपावृत वृष धातोः प्राविट एवं उपावृट व्यथ धातोः मर्मावित हृदयावित श्वावित रुच धातोः नीरुक अभिरुक सह धातोः तृतीयषट् एवं तन धातोः तरित्रत् अत्र सर्वत्र क्युप् प्रत्ययः वर्तते क्युप् इति सूत्रं वर्तते क्युप् प्रत्यय विधायकं तेन अत्र क्युप् प्रत्ययः गमः क्वाविति गमादीनाम् इष्यते ततः तनोतेरपि अनुनासिक लोपः गमः क्वौ इति गमः क्वौ इति गमादीनाम् इष्यते अर्थात तत्रापि किमिष्यते अत्र यथा उक्तमत्र तो गमः क्वौ क्वौ इति गमादीनाम् इष्यते ततः तनोतेरपि अनुनासिक लोपः अर्थात यथा गमः मकारस्य अनुनासिकस्य लोपः भवति तथैव अत्र तनोः तकारस्य लोपः भवति तरि तत् इति भवति क्वौ इति किं परिहणनम् अत्र लुट् प्रत्ययः वर्तते अत्र नः धातु लुट् प्रत्यय परिहणनम् इति भवति अत्र क्युप् प्रत्ययस्य अभावात् अत्र दीर्घः न भवति परि इत्यत्र ह्रस्वः एव परिणहन् इति भवति अन्यथा परीणहन् इति स्यात् एवं एतयोः सूत्रयोः व्याख्यानं काशिका दृष्ट्या जातं वर्तते अधुना वयम् अत्र भाष्य दृष्ट्या अनयोः सूत्रयोः विचारः क्रियते भाष्यकारः कथयति किमर्थम् अंचति नह्यादिषु ग्रहणं क्रियते अर्थात अत्र अंच धातु विषये यत्र क्युन् प्रत्ययः भवति नः धातु विषये यत्र क्युप् प्रत्ययः भवति तो एतेषां विषये अत्र क्वि इत्यस्य ग्रहणस्य का आवश्यकता किमर्थं क्वि इति ग्रहणं क्रियते तदा उच्यते यत्र क्वि नास्ति ल्युट् प्रत्ययः वर्तते तत्र न भवेत् इह मा भूत् समञ्चनम् उपनहनम् तदा उच्यते एतत्तु उदाहरणं प्रयोजनत्वेन न भवितुमर्हति कथमिति तत्र उच्यते नैतदस्ति प्रयोजनम् एतत् प्रयोजनं नास्ति कथमिति उत्तरपदे इति वर्तते अर्थात उत्तरपदे परे पूर्वपदस्य दीर्घाधिकार्यं भवति समः सम इत्यत्र उत्तरपदे परे समः अत्र अंच उत्तर अत्र क्युप् प्रत्ययान्ते उत्तरपदे परे समः सम इति आदेशः भवति न निवृत्ति वृद्धि इत्यादि सूत्रेण अत्र पूर्वपदस्य अन्तस्य दीर्घः भवति अतः सर्वं कार्यम् उत्तरपदे परे भवति
न च अंतरेण क्विपम अंचति नह्यादयः उत्तरपदानि भवन्ति। अत्र क्विप प्रत्ययम विना अंच धातु न हि वृष्टि वृषि इत्यादि धातवः उत्तरपदत्वेन गृहीताः न स्युः यदा क्युप ग्रहणं न क्रियते तदा उच्यते तत्र अंतरेण क्युप ग्रहणं किवन्त्वे एव भविष्यति। अत्र क्युप ग्रहणं विनापि क्युवन्ते एव कार्यमत्र भविष्यति। कथं भविष्यति? तदादि विधिना प्राप्नोति। अत्र तदादि विधिना अत्र भविष्यति। यतोहि अत्र पदं यद् भवति तर्हि प्रकृति प्रत्ययान्त विशिष्ट समुदाय तत्र प्रकृति प्रत्यय समुदाय प्रकृति प्रत्यय विशिष्ट समुदायः तत्र प्रत्ययान्तत्वेन गृह्यते। अतः तेन रूपेण अत्र स्यात्। अत्र प्रश्नः भवति तदादिविधिना कथं भवितुमर्हेत्? अत्र विषये कैयटः व्याख्याति। सः कथयति अतः क्रिकम इत्यादौ धातुग्रहणे इष्टः तदादिविधिः। धातुग्रहणेऽपि तदादिविधिः इष्टः भवति। तेन अत्रापि धातुग्रहणे तदादिविधिः स्यात्। तदात्वेन क्युप् प्रत्ययान्तस्यैव ग्रहणं स्यात्। फलतः तत्र क्युप् प्रत्ययान्ते उत्तरपदे परे पूर्वपदस्य अत्र अन्त्यस्य दीर्घः भवति। नहि वृषि इत्यनेन समासम् इति सूत्रेण च अत्र समः इति उपसर्गस्य स्थाने सम इति आदेशः भवति। तो अनेन रीत्या कार्यं सिद्ध्यति। अतः अत्र क्विब ग्रहणस्य आवश्यकता न क्विग्रहणस्य अत्र आवश्यकता नास्ति इति एवं रूपेण अत्र व्याख्यानं जातम्। एतद्विषये नागेशः कथयति न चान्तरेण क्युब् ग्रहणं क्विबन्त एव भविष्यति इति प्रतीकमादाय कथयति क्युब् ग्रहणं क्युन् विचोः उपलक्षणम्। अत्र क्युब् ग्रहणं क्युन् प्रत्ययस्य विच प्रत्ययस्यापि उपलक्षणं भवति। अतएव सूत्रे व प्रत्यये चरितार्थमिति इति व प्रतीति चरितार्थम्। अत्र क्युब् ग्रहणस्य या व्यर्थता अत्र संपादिता तद् विषये अत्र वार्तिककारः कथयति अंचति नह्यादिषु क्युब् ग्रहणानर्थक्यं यस्मिन् विशिष्टदावल ग्रहणे। अंचति नह्यादिषु अत्र क्युब् ग्रहणम् अनर्थकम्। अर्थात् क्युब् ग्रहणस्य न किमपि प्रयोजनम् अत्र सिद्ध्यति। किं कारणम्? तत्र कारणं भवति यस्मिन् विधिस्तदावल ग्रहणे अलग्रहणेषु एतद् भवति। अत्र अलग्रहण विषये अत्र यस्मिन् विधिस्तदादौ अलग्रहणे अलग्रहण विषये तदादि विधि भवति। अलग्रहणेषु तदादि विधि भवति न चेदम् अलग्रहणम्। तो एवं तर्हि सिद्धे सति यद अंचत नह्यादिषु क्युब् ग्रहणं करोति तेन आचार्यः ज्ञापयति अन्यत्र धातु ग्रहणे तदादि विधिर्भवति। अन्यत्र अर्थात् अलग्रहण भिन्न विषये यद्यपि यस्मिन् तदावल ग्रहणे इति सूत्रेण अलग्रहण विषये एव तदादि विधि भवति, किन्तु अत्र अलग्रहणं नास्ति। तथापि भाष्यकारेण अत्र तदादि विधि कथितः। अनेन ज्ञायते एवं सिद्धे सति यद अंचति नह्यादिषु क्युब् ग्रहणम् अत्र सूत्रकारः करोति तेन सूत्रकारः आचार्यः ज्ञापयति अन्यत्र अर्थात् अलग्रहणादन्यत्रापि धातुग्रहणे तदादि विधिर्भवति। प्रश्नः भवति भवतु नाम ज्ञापयतु भवान्, तर्हि तस्य ज्ञापनस्य प्रयोजनं किं स्यात्? उच्यते अतः क्रिकमि कंस कुंभ पात्र कुशाकर्णी श्वनव्ययस्य इत्यत्र अयस्कृत अयस्कार इत्यपि सिद्धं भवति।
उभयमपि सिद्ध्यं भवति। अयस्कृत इत्यभवति, अयस्कार इत्यपि भवति। अन्यथा अयस्कृत इत्येव अत्रैव स्यात्। कथमिति? अतः क्री कमि कंस इत्यत्र क्री इति ग्रहणं कृतम्। तो क्री इत्यनेन स्वरूपस्य ग्रहणं तथा भूतानुपूर्वे पूर्व्याः ग्रहणं स्यात्। फलतः अत्र अयस्कृत्यत्र क्री स्वरूपस्य सत्वात् तथा अतः परस्य विसर्गस्य अत्र सकारः स्यात्। तेन अयस्कृत इति स्यात्, किन्तु अयस्कार इत्यस्य ग्रहणं न स्यात्। किन्तु यदा अलग्रहणे भिन्नस्थलेपि धातुग्रहणे तदन्तग्रहणं क्रियते, तदादिग्रहणं क्रियते, तदा कार इत्यस्यापि ग्रहणं भवति। तेन तत्रापि विसर्गस्य सकारः सिद्ध्यति। अतः अयस्कृत अयस्कार अनयोः उभयोरपि सिद्धिर्भवति। तात्पर्यम् एवमस्ति, अलग्रहणेऽपि धातुग्रहणे तदादिभिधिर्भवति इति अनेन ज्ञाप्यते। स च तदन्तविधिवत् विधि विधान विधिभाग सन्निपाते भवति। अतः कृकमि इत्यत्र समासानुवृत्त्या समासाक्षिप्तं यत् उत्तरपदं तत्करोति न विशेष्यते इति अत्रापि तदादिविधि भवति। षुड्विधौ तु विशेष्यस्य असन्निधानात् तदादिविध्यभावे अंतरंगत्वं धातूपसर्गाश्रयत्वात् अत्र षुट् उच्यते। षुट् अत्र भवति, तेन अत्र कार्यं सिद्ध्यति। अन्यथा अयस्कृते इत्येव सिद्ध्येत, अन्यस्य सिद्धिर्न भवितुमर्हेत्। एवं भूतः विचारः एतस्मिन् सूत्रे समागतः। अधुना अग्रेपि सूत्रद्वयस्य सहैव व्याख्यानं भाष्ये वर्तते। आदिमं सूत्रं तत्र वर्तते विश्वग्देवयोश्च टेरद्यञ्चतौ वप्रत्यये। अपरं सूत्रं वर्तते सहस्य सद्ध्रि। पूर्वम् अनयोः सूत्रयोः यः काशिका ग्रन्थः तं विचारयामः। अत्र विश्वग्देवयोष्टे रद्यञ्चताव प्रत्यये इति सूत्रविषये पूर्वमुच्यते। विश्वग्देव इत्येतयोः सर्वनाम्नः टेः अद्रि इति अयम् आदेशः भवति। कदा भवति? अञ्चतौ व प्रत्ययान्ते उत्तरपदे परे। यथा अत्र विश्वक् अञ्चति, देवम् अञ्चति इति एवं अत्र विग्रहः वर्तते। क्युप् प्रत्यये सति क्युप् च इति सूत्रेण अत्र क्युप् प्रत्ययः, यतोहि तत्र कर्मण्युपपदे अत्र धातोः क्युप् प्रत्ययः भवति। अत्र कर्म भवति विश्वक् इति, देव देव इति। विश्वम् अञ्चति, विश्वक् अञ्चति, देवम् अञ्चति इति विग्रहः। अत्र अंच धातोः अत्र क्युप् प्रत्ययः, क्युप् प्रत्ययान्तः अत्र अंच इति भवति। पूर्वपदम् अत्र वर्तते विश्वक् इति देव इति। तत्र उभयोः पूर्वपदयोः अत्र यः टी वर्तते तस्य स्थाने अद्रि इति अयम् आदेशः भवति। कस्य कस्य स्थाने भवति? विश्वक् शब्दस्य, देव शब्दस्य, सर्वनाम संज्ञकस्य शब्दस्य टेः अद्रि इति आदेशः भवति अनेन सूत्रेण। यतो विश्वग्देवयोश्च अत्र चकारात् एतस्मात् सूत्रात् प्राक् यत् सूत्रं वर्तते आ सर्वनाम्नः, तस्मात् सर्वनाम्नः इत्यस्यानुवृत्तिरत्र क्रियते। तेन अर्थः भवति विश्वग्देव शब्दयोः सर्वनाम संज्ञकानां शब्दानां च यः टिः तस्य स्थाने अद्रि इति अयम् आदेशः भवति। वप्रत्ययान्तते
प्रत्ययान्ते अंचतौ उत्तर पदे परे। तेन विश्वम विश्वक अंचति इति विश्वद्र्यंग, देवम अंचति देवद्रंग यतो यत्र अद्रि इति तेह अस्थाने भवति। एवं तम अंचति इति तद्र्यंग, यम अंचति इति यद्र्यंग। एवं भूताः एते प्रयोगाः प्रदर्शिताः। अद्रि सद्भ्योः अन्तोदात्त निपातनम कृत स्वर निवृत्त्यर्थम। तत्र अन्तोदात्त निपातनम भवति अद्रि सद्रि शब्दयोः। अन्तः अत्र उदात्तः भवति। पदम कृत स्वर निवृत्त्यर्थम, कृत स्वरस्य निवृत्त्यर्थम। कति कारकोपदात् कृत इति सूत्रेण अत्र स्वरस्य प्राप्तिर्भवति, तस्य निवृत्त्यर्थम एवं क्रियते। तत्र यणादेशे कृते उदात्त स्वरितोरेण स्वरितोनुदात्तस्य इत्येष स्वरासिद्ध्यति। उदात्त स्वरितस्थानिकौ उदात्तस्थानिकस्य स्वरितस्थानिकस्य यणः परस्य अचः स्वरितस्य यणः तत्र यणः परः यः अनुदात्तः सः स्वरितः भवति इति एतत् सूत्रस्य तात्पर्यं वर्तते। विश्वग्देवयोश्च इति किम्? अश्वाची, अश्वाची इत्यत्र अश्व शब्दः वर्तते, अतः अत्र न प्रवर्तते एतत् सूत्रम्। एवं अंचतो इति किम्? अंच धातुरेव स्यात्। विश्वग्युक्, विश्वक् युज्यते, अत्र न भवति। वप्रत्यय इति किम्? विश्वगञ्चनम्, अत्र अंच धातु ल्युट् प्रत्यय, अत्र न भवति। व प्रत्यय ग्रहणम अन्यत्र धातु ग्रहणे तदादि विधि प्रतिपत्त्यर्थम इति अत्र प्रतिपाद्यते। तेन अयस्कृतम अयस्कार इत्यत्र अतः क्रमिकुं अतः क्री कमि कंस कुंभ पात्र इति सत्वं भवति। अयं विचारः पूर्व सूत्रे समागतः। यस्य सूत्रस्य व्याख्यानं पूर्वमेव जातम् अस्ति। छंदसि स्त्रियां बहुलमिति वक्तव्यम् एकम् अपरं वार्तिकं वर्तते। एतद् वार्तिकं कथयति छंदसि विषये स्त्रीलिंगे बहुलं भवति, अर्थात यत्र विश्वपूर्वक अंच धातुः घृतपूर्वक अंच धातुः भवति स्त्रीलिंगे, तत्र किं भवति? तत्र बहुल अद्रि इति आदेशः भवति। तथा विश्वाची इत्यत्र न भवति, घृताची इत्यत्र न भवति, कद्रीची इत्यत्र तु भवत्येव, अत्र जायते। एवं एतस्य सूत्रस्य विषये विचारः सञ्जातः। अपरं सूत्रं वर्तते अत्रैव सहस्य सद्रि। स इत्यस्य सद्रि इति अयम् आदेशः भवति। अत्रापि क्विप् प्रत्ययान्ते तत्र व प्रत्ययान्ते अंच धातौ उत्तरपदे परे। यथा सः अंचति इति विषये अत्रापि क्विप् प्रत्ययः स्रवापहारलोपः। अत्र अनेन सूत्रेण सः स्थाने अद्रि सद्रि इति आदेशः भवति। तेन सद्रं सद्रञ्चौ सद्रञ्च सद्ध्री च सद्ध्री च एवं भूतानि उदाहरणानि एतस्य भवन्ति। अत्र भाष्यग्रन्थः अद्रि सद्ध्योः अन्तोदात्तवचनं कृतस्वर निवृत्त्यर्थम्, अर्थात अद्रि रूपः यः आदेशः अत्र भवति, एवं सद्र रूपः आदेशः यः सः स्थाने भवति। एतौ द्वावपि आदेशौ उदात्तौ भवतः अन्तोदात्तौ भवतः इति वचनम् अत्र क्रियते। तेन किं भवति? तत्र अन्तोदात्तौ एतो भवतः। अनेन किमायाति? कृतस्वर निवृत्त्यर्थम्। अत्र कृतस्वरस्य निवृत्तिर्भवति। कृतस्वर विधाय गतिकारकोपदात् कृत इति सूत्रेण कृतस्वरस्य प्राप्ति भवति, तस्य निवृत्तिः अत्र जायते। तस्य व्याख्यानं विदधाति भाष्यकारः। अद्रि सद्ध्योः अन्तोदात्तत्वं वक्तव्यं। किं प्रयोजनं?
कृतस्वर निवृत्त्यर्थम कृतस्वरो माभूत विश्वद्र्यंग विश्वद्र्यांचो विश्वद्र्यंच सध्र्यंग सध्र्यंचौ सध्र्यंच उदात्त स्वरितो स्वरितो उदात्तस्य इति सूत्रेण स्वरितः अंचति अकारः भवति। एवं व्याख्यानम् एतत् सूत्रस्य अग्रे तावत् तत्रैव उच्यते तत्र छन्दसि स्त्रियां प्रतिषेधो वक्तव्यः। छन्दसि विषये स्त्रियां प्रतिषेधो वक्तव्यः तत्र न भवति उदात्तव्यम्। यदि छन्दसि स्त्रियां प्रतिषेधः कथम् उच्यते सा कद्रीचि इति प्रयोग कथं स्यात् तदा उच्यते एवं तर्हि छन्दसि स्त्रियां बहुलम् छन्दसि स्त्रियां बहुलम् एवं वक्तव्यम् तेन कुत्र कुत्र क्वचित् भवति क्वचित् न भवति। एवं एतस्य सूत्रस्य व्याख्यानं तत्र जातम्। अग्रे तावत् सूत्रं वर्तते ध्व्यन्त रूपसर्गेभ्योपीत इति सूत्रमस्ति। एतत् सूत्रविषये काशिकाकारः कथयति द्वि अन्तर इत्येताभ्याम् उपसर्गात् चोत्तरस्य अवित्येतस्य अप इत्येतस्य ईकारादेशः भवति अर्थात् द्विशब्दात् परस्य अंतर्शब्दात् परस्य अपशब्दस्य यः अकारः तस्य ईकारादेशः भवति यथा द्वीपम अंतरीपम। तो दीपम अंतरीपम इत्यत्र उभयत्र अत्र अपशब्दः वर्तते। द्विर्गतः आपः यस्मिन् द्विर्गता आपः अस्मिन् तत्स्थानं द्वीपम इति कथ्यते। द्विर्गता आपः अस्मिन् इति विग्रहः। अत्र ऋक्पुरुधु कथा मानक्ष इति सूत्रेण अत्र समासान्त आकारः भवति तेन द्वीप इति भवति अन्यथा अपशब्दः स्त्रीलिङ्गः नहीं बहुवचनम् वर्तते अतः अतएव इमा आपः इति एव रूपेण बहुवचनान्तः नित्यस्त्रीलिङ्गः शब्दः आपशब्दः भवति। तो अत्र एवं एतस्य विषये अत्र समाधानं वर्तते। एतस्य द्वीपम अंतरीपम समीपम वीपम नीपम एते सर्वेपि शब्दाः अत्र सिद्ध्यन्ते। समापयित्वे प्रतिषेधो वक्तव्यः समपूर्वक अपशब्दः यः वर्तते तत्र ईत्व न भवति। समापम नामदेव यजनम् अपरः ईत्वम् अनवर्णात् इति वाच्यं वक्तव्यम्। अनवर्णात् अवर्णात् परस्य न भवति अनवर्णात् इति कथ्यते। इयमाभूत् प्रापम परापम अत्र न भवति। अपशब्दं प्रति क्रियायोगाभावात् उत्सर्गग्रहणं प्राद्युपलक्षणार्थम् तदा उच्यते भवतः अत्र यत् कथनं वर्तते द्वि अंतर इत्येताभ्याम् उपसर्गात् च उत्तरपदस्य आप इत्यस्य ईकारादेशः। तो अत्र अपशब्दे उत्तरपदे परे उपसर्गः कथं गृहीतः स्यात्। यतो हि प्रादिनाम् उपसर्गसंज्ञा या भवति सा च क्रियायोगे भवति। अपशब्द योगे तेषाम् उपसर्गत्वं कथं भवितुमर्हति इति प्रश्नः जागर्ति। तद्विषये अत्र उच्यते अपशब्दं प्रति क्रियायोगाभावात् उपसर्गग्रहणं किमर्थं प्राद्युपलक्षणार्थं प्रादिनाम् उपलक्षणार्थं वर्तते। तो एवं रीत्या एतस्य सूत्रस्य विचारः काशिकायां समागतः। पश्यामस्तावत् भाष्यग्रन्थं समापयित्व प्रतिषेधः सम उपसर्गात् अपशब्दे परे अत्र इत्वस्य प्रतिषेधः भवति। समापम नामदेव यजनम् इत्येव भवति। अथवा अत्र एवम् उच्यते ईत्वम् अनवर्णात् इति वक्तव्यम्
अनवर्णात् अत्र परः यः आप शब्दः तस्य इ इति आदेशः भवति, तेन समीपम् अन्तरीपम् इति जातम् आसीत्, अत्र तु न भवति, प्रापं परापम् इत्यर्थः। एवम् अत्र विचारः सञ्जातः। अग्रे तावत् अपरं सूत्रं वर्तते ऊदनोर्देशे। ऊदनोर्देशे इत्यस्य व्याख्यानं काशिकायां यद्वर्तते, अनोः उत्तरस्य आप ऊकारादेशः भवति देशाभिधाने, अर्थात अनु इति उपसर्गात् परस्य आप शब्दस्य अकारस्य ऊकारादेशः भवति। यह अत्र कदा भवति? देशाभिधाने, यथा अनूपो देशः, अनूप नामकः देशः कश्चन वर्तते, अत्र अनुपश्चात् वर्तते, देशाभिधान नामकम् अत्र स्वरूपं वर्तते। अतः अत्र आप घटकस्य अकारस्य ऊकारादेशः भवति, अनूप इति शब्दः निष्पद्यते। एवं प्रश्नः भवति, ऊदनोर्देशे इत्यत्र देशग्रहणं किमर्थम्? तस्य समाधानं भवति अन्वीपम्, अत्र देशवाचकम् एतत् पदं नास्ति, अतः अत्र प्रवृत्तिर्नैव जायेत। दीर्घोच्चारणम् अवग्रहार्थं, दीर्घोच्चारण अत्र यत् कृतं वर्तते तत् अवग्रहार्थम्, अर्थात् पृथक्तया बोधनार्थम्। अनु ऊपः अनूपः इत्येव रूपेण तस्य छेदः भवति। अस्य तृतीयास्थस्यान्यस्य दुर्गाशीराशीस्था दुराशीरा शास्था स्थितोत्सुको तिकारक रागच्छेषु इति सूत्रम्। एतस्य अर्थं वदति काशिकाकारः, अषष्ठीस्थस्य अतृतीयस्थस्य च अन्य शब्दस्य दुगागमो भवति, यथा आशीष शब्दः। तो एवं अत्र उच्यते अषष्ठीस्थस्य अतृतीयस्थस्य च अन्य शब्दस्य दुगागमः भवति, आशीष आशा आस्था आस्थित उत्सुक ऊतिकारक राग राग छ इत्येतेषु परतः अत्र भवति। यथा अन्या आशीः अन्याशीः अन्यदाशीः, आशा प्रधानम्, तत्र अन्या आशा अन्यदाशा, अन्या आस्था अन्यदास्था, अन्यः आस्थितः अन्यदास्थितः, अन्य उत्सुकः अन्यदुत्सुकः। एवं एतस्य स्वरूपम् अत्र वर्तते। एवमेव अन्य उत्सुकः अन्यदुत्सुकः, अन्याऊतिः अन्यदूतिः। अग्रे तावत् उच्यते, अन्यस्य कारकम् अन्यत् कारकम्, अन्य कारकम् इत्यत्र एतस्य अन्वयः। अन्यस्य इदम् अन्यदीयम् एतद् भवति। अत्र च अस्य च द्विर्नयग्रहणं लिङ्गम्, यत्र द्वयोः नयोः ग्रहणं भवति तत्र प्रवर्तते। अत्र अग्रे सूत्रं यत् सूत्रम् एतस्य व्याख्यानं काशिकायां जातं तस्यै विषये वदामः वयम्। अत्र भाष्ये कथम् एतस्य विचारः अत्र प्रवृत्तः वर्तते। अत्र विषये अत्र
उच्यते तावत्। उदनोर्देशे इत्यत्र कथितमस्ति दीर्घोच्चारण किमर्थम्, अत्र दीर्घोच्चारण किमर्थं कृतं वर्तते। तदा उच्यते न उदनोर्देशे इत्येव उच्येत, अर्थात् ह्रस्व उकारः उच्यते। प्रश्नः भवति का रूपसिद्धिः स्यात्, उच्यते अनूपम् इत्येव भवेत् सवर्णदीर्घत्वेन, उच्यते न सिद्ध्यति। अत्र किं स्यात्, अवग्रहे हि दोषः स्यात्, अवग्रहे अत्र दोषः स्यात्। कथम् अवग्रहे दोषः स्यात्, तात्पर्यमेव वर्तते अत्र यदा अत्र पदकारः यत् पदभागम् एतस्य अत्र निर्देशयिष्यन्ति तदा अत्र किं स्यात्, तदा अत्र तथा भूतं स्वरूपं न भवितुमर्हेत्, सवर्णदीर्घत्वादिकं न स्यात्, अवग्रहः अत्र स्यात्, तन्न भवेत्। एतदर्थम् एतत् क्रियते। न लक्षणेन पदकाराः अनुवर्त्याः पदकाराणाम् अनुवर्त्यैः तत्र एवम् इत्थम् अत्र विचारः अत्र संजातः। अर्थात् अत्र अवग्रहे दोषस्य सत्त्वात् अत्र दीर्घः उकारः क्रियते, तेन अवग्रहः अत्र सिद्ध्यति इति तात्पर्यम्। अग्रे तावत् सूत्रं वर्तते अषष्ठ्य तृतीयास्थस्यान्यस्य दुगाशीरा शास्था स्थितोत्सु कोतिकारक रागच्छेषु। एतस्य सूत्रस्य विषये अत्र काशिकाकारः वदति यत् अषष्ठीस्थस्य अतृतीयस्थस्य चान्य शब्दस्य दुगागमः भवति। आशिष आशा आस्था आस्थित उत्सक ऊतिकारक राग छ इत्येतेषु परेषु। यथा अन्य आशी अन्यदाशी अन्य आशा अन्यदाशा एवं रूपेण एतस्य विषये अत्र पूर्वं समाहितमासीत्। अत्र विषये वदामस्तावत् अत्र अधिकः विचारः नास्ति, केवलम् एतदेव अत्र भाष्यकारः कथयति अषष्ठ्य तृतीयस्थस्य इत्युच्यते तत्र इदं न सिद्ध्यति, अन्यस्य इदम् अन्यदीयम् इति कथं स्यात्। अषष्ठ्य तृतीयस्य यतोहि अत्र तु अन्यस्य इदम्, अत्र तु षष्ठ्यन्तमेव अन्यस्य इति पदं वर्तते। अषष्ठ्य अतृतीयस्थस्य इति भवान् वदति, तत्र कथम् एतस्य सिद्धिः स्यात् अन्यस्य इदम् अन्यदीयम्, अन्यस्य कारकः अन्यत् कारकः। तदा उच्यते एवं तर्हि अविशेषेण अन्यस्य दुक् कारकयोः इत्युक्त्वा ततो वक्ष्यामि अषष्ठ्य तृतीयास्थस्याशी राशास्था स्थितोत्सुकोतिरागेषु पूर्वम् अन्यस्य दुक् कारकयोः, अर्थात् अन्य शब्दस्य दुक् इति आगमः भवति छ प्रत्यये कारके च परे, एवं अत्रस्य न कश्चन दोषः, कारक शब्दे च परे, छ प्रत्यये कारक शब्दे च परे, तेन अन्यस्य इदम् अन्यदीयम् अन्यस्य कारकः अन्यत् कारकः इत्येव रूपेण सिद्ध्यति। अतः अत्र कश्चन दोषः न भवति इत्येव रूपेण प्रतिपादितम्। अग्रे तावत् सूत्रं वर्तते यद् व्याख्येयमस्ति कोः कत् तत्पुरुषेचि कु इत्येतस्य कत् इति अयम् आदेशः भवति तत्पुरुषे समासे कदा अजादौ उत्तरपदे। यथा कुत्सितः अजः इति कदजः, कुत्सितः अश्वः इति कदश्वः, कुत्सितः उष्ट्रः इति कदुष्ट्रः, कुत्सितम् अन्नम् इति कदन्नम्। अत्र सर्वत्र कु इत्यस्थाने कत् इति आदेशः भवति। अच्पर एवं रूपेण एतस्यापि सिद्धिः जायते। तत्पुरुषे इति किम्, कृष्टो राजा, पृष्टश्चासौ राजा इति अत्र न भवति। अचिति किं, कुब्राह्मणः कुपुरुषः, यतोहि अत्र प्रशंसा विषये नास्ति। अथ च अत्र कृष्टो राजा इत्यत्र तत्पुरुष समासः नास्ति, अतः एवं भवति।
कुब्राह्मण इति तत्पुरुष समासः किन्तु अत्र अच् परता नास्ति कुपुरुषः कुब्राह्मण इति कद्भावे त्रावुपसंख्यानम् कद्भावे अत्र त्रि इति शब्दस्यापि ग्रहणं करणीयं कुत्सिताः त्रयः इति कत्त्रयः अत्रापि कद इति आदेशः भवति तेव रूपेण एतस्य सूत्रस्य अपि व्याख्यानम् अत्र सञ्जातं वर्तते तेन अग्रे तावत् भाष्यकारः एतद्विषये किं कथयति कद्भावे त्रावुपसंख्यानं कर्तव्यम् इत्येव वार्तिकम् अत्र व्याख्याति किमिदं कत्त्रयः इति कुत्सिताः त्रयः कत्त्रयः के वा त्रयः न बिभ्रयुः कत्त्रयः ते वा त्रयः ते त्रयः के सन्ति न बिभ्रयुः ये भारं न वोढितवन्तः ते भवन्ति अत्र क्षेपार्थे अत्र किं शब्दः वर्तते तेन कत्त्रयः इत्यस्य रूपस्य जायते तो एवं भूतं शोभनं व्याख्यानम् अत्र जातम् अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।